नमस्ते प्रिय प्रेक्षकाः। अत्र अस्माकं चर्चा विषयः योगविषयम् अधिकृत्य भवति। ज्योतिषशास्त्रे योगविषयः अत्र दिग्ग्रहयोग चर्चामेव वयं करोमि। अत्र दिग्ग्रहयोगे च अद्य द्वयोः ग्रहयोः परस्परसम्मेलनं संयोजनं कीदृशरीत्या भविष्यति इति पठनमेव अहं करोमि। अत्र द्विग्रहयोगकर्तारौ द्वौ ग्रहौ स्तः। कौ तौ ग्रहौ कुजः बुधश्च। कुजौ बुधौ संयोज्य योगः करोति। अत्र शत्रुग्रहौ भवतः एदौ। कुजस्य शत्रुः भवति, परमशत्रुः भवति बुधः। बुधविषये च ईदृशरीत्या च, परन्तु तेषां संयोगे प्रबलः योगः एव जनयति। अत्र प्रकरणं भवन्तः पठतु। मूलादिस्नेहगूढैः व्यवहरति वणिक् बाहुयोद्धा स सौम्ये। स सौम्ये। सौम्यः कः? बुधः भवति। सोमस्य अपत्यं पुमान् सौम्यः। सौम्येन बुधेन सह कुजः। कुज बुध योगे कीदृशं नरः जनयति? मूलादिस्नेहगूढैः व्यवहरति वणिक्। सः वणिक् भवति। एष योगजातः वणिक् भवति। वणिक् इत्यस्य वाणिज्यकारः इत्यर्थः। वाणिज्यं यः वाणिज्यं करोति सः वाणिज्यकारः। वणिक् इत्यस्य वाणिज्यकारः मर्चेण्ट् इति आङ्ग्लभाषायां वक्तुं शक्यते। कीदृशरीत्या सः वणिक् भवति? सः मूलादिस्नेहगूढैः व्यवहरति। मूलादि मूलमित्यस्य वृक्षस्य मूलमिति अवगम्यते। अत्र अस्य प्रकरणस्य मूलमिति भावस्य विशदीकरणम् आचार्यैः इत्थं दीयन्ते। अत्र मूलशब्देन वृक्षस्य नाळेन, पत्रेण, पुष्पेण, फलेन, निर्यासेन, निर्यासमिति मलयाळविषये पश इति उच्यते, निर्यासेन, वल्केन च इत्यर्थः ग्राह्यः। अतः सः मूलादिना व्यवहरति। अतः परं स्नेहादिना, स्नेहमित्यस्य ज्योतिषशास्त्रे तैलं, घृतं, वसा, मज्जा च अवगन्तुं शक्यते। अतः मूलादि स्नेहकूढैः, कूढः इत्यस्य वञ्जकः इत्यर्थः। परेषां वञ्जकः भवति सः कूढः। अत्र असत्यकर्मणा, असत्यवचनेन, कृत्रिमरीत्या च सः कापट्येन धनं सम्पादयति इत्यर्थः। अतः मूलादि स्नेहकूढैः सः व्यवहरति। सः वणिक् च भवति। अत्र व्यवहरति इत्यस्य सः व्यवहारं करोति। सः स्वस्य कर्म, व्यवहारकर्म करोति इत्यर्थः। पुनः सः बाहुयोद्धा भवति। सः मल्लः भवति। अत्र अर्थवैपुल्यं कर्तुं शक्यते। सः युद्धपराक्रमादीन् प्रकटयन् तथा कायिकपरिशीलनादि च धनसम्पादनं करोति। कराटे, कलरी, कुंफु प्रभृतिषु आयोधनकलासु सः परिशीलकः भवति। अथवा येषां कर्मणां स्वामित्वेन अधिपः भूत्वा च तादृशकलाशालाः अथवा कायिकशालाः आरभ्य सः धनसम्पादनं करोति, धनम् आर्जयति इत्यर्थः। अतः एषः दिग्ग्रहयोगः अत्यन्तम् उपकारप्रदं भवति जातकविषये। अत्रापि कुजः सत्त्वग्रहः भवति, पराक्रमी भवति। बुधश्च
പ്രജ്ഞാസമന്വിതശ്ച ഭവതി. അതः തയോः योगः कौडिल्येन कुटिलतया धनार्जनविषये अत्यन्तं समर्थजनकं भवति इति अर्थः. धन्यवादः.